श्री अघोरमूर्तिस्तोत्रं वा अघोरस्तोत्रम्। ॐ श्री गणेशाय नमः। श्री भैरव उवाच। कैलासशिखरासेनं भक्तानुग्रहकाम्यया पप्रच्छ प्रणता देवी भैरवं विगतामयं ब्रह्मादिकारणातेतं स्वशक्त्यानन्दिनिर्वरं नमामि परमेशानं स्वच्छन्दं वीरनायकं। श्रीदेवी उवाच। प्रायश्चित्तेषु सर्वेषु समयोल्लङ्घनेषु च महाभयेषु घोरेषु तीव्रोपद्रवभूमिषु छिद्रस्थानेषु सर्वेषु उपायं वद मे प्रभो येनायासेन रहितो निर्दोषश्च भवेन्नरः। श्रीभैरव उवाच। शृणु देवे परं गुह्यं रहस्यं परमाद्भुतं सर्वपापप्रशमनं सर्वदुःखाभयप्रदं। प्रायश्चित्तेषु सर्वेषु तीव्रेष्वपि विशोधनं सर्वच्छिद्रापहरणं सर्वार्ते विनिवारणं समयोल्लङ्घने घोरे जपादेव विमोचनं भोगमोक्षप्रदं चैव सर्वसिद्धे फलावहं। शतं जाप्येन शुध्यन्ते महापातकिनोऽपि ये तद्दर्धं पातकं हन्ति तत्पादेनोपपातकं। कायिकं वाचिकं चैव मानसं स्पर्शदोषजं प्रसादादिच्छया वापि सकृज्जपेन शुध्यते। यागारम्भे च यागान्ते पठितव्यं प्रयत्नतः नित्ये नैमित्तके काम्ये परस्याप्यात्मनोऽपि वा। निच्छिद्रकरणं प्रोक्तमभावपरिपूरकं द्रव्यहीने मन्त्रहीने योगज्ञानविवर्जिते भक्तिश्रद्धाविरहिते शुद्धिशून्ये विशेषतः मनोविक्षेपदोषे च विलोमे पशुवीक्षिते विधिहीने प्रमादे च जप्तव्यं सर्वकर्मसु। नातः परतरो मन्त्रो नातः परतरास्तु ते नातः परतरा काचित् सम्यक् सत्यं गिरा प्रिये। इयं समयविद्यानां राजराजेश्वरे स्तुते। परमाप्यायनं देवे भैरवस्य प्रकीर्तितं प्रीणनं सर्वदेवानां सर्वसौभाग्यवर्धनं। स्तवराजमिमं पुण्यं शृणुष्वावहिता प्रिये। ॐ नमः परमाकाश शायिने परमात्मने शिवाय परमं शान्तं गिरानन्दपदायते। अवाच्याय प्रमेयाय प्रमात्रे विश्वहेतवे महासामान्यरूपाय सत्तामात्रैकरूपिणे घोषादिदशधा शब्द बीजभूताय शम्भवे नमः शान्तोग्रघोरादे मन्त्रसंरम्भगर्भिणे रेवतिस्रज विश्रम्भ समाश्लेष विलासिने नमः समरसास्वाद परानन्दोपभोगिने भोगपाणये नमस्तुभ्यं योगीश पूजितात्मने द्वयनिर्मूलनोद्योग समुल्लासितमूर्तये हरप्रसरविक्षोभ विस्पष्टाक्षरमूर्तये नमो मायास्वरूपाय स्थाणवे परमेष्टिने घोरसंसारसंभोग दायिने स्थितिकारिणे कालादेक्षितिपर्यन्तं पालिने विभवे नमः। रोहणाय महामोह ध्वन्त विध्वंस हेतवे हृदयाम्बुज संकोच भेदिने शिवमानवे भोगमोक्षफलप्राप्ते हेतुयोगविधायिने नमः परमनिर्वाण दायिने चन्द्रमौलये घोष्याय सर्वमन्त्राणां सर्ववाङ्मयमूर्तये नमः सर्वाय सर्वाय सर्वपापापहारिणे। रवणाय रवान्ताय नमोतरावराविणे नित्याय सुप्रबुद्धाय सर्वान्तरतमायते घोषाय परनादान्त चराय खचरायते नमो वाक्पतये तुभ्यं भगाय पररूपिणे रवणाय रतेशार्ङ्ग देहिने चित्रकर्मणे नमः शैलसुतामात्रे विश्वकर्त्रे महात्मने नमो मारप्रतिष्ठाय सर्वन्ते पदगायते नमः समस्ततत्त्वाय व्यापिने चित्स्वरूपिणे खेद्वाराय भद्राय नमस्ते रूपरूपिणे परापरपरिस्पन्द मन्दिराय नमोऽस्तु ते भरिताखिलविश्वाय योगगम्याय योगिने नमः सर्वेश्वरेशाय महाहंसाय शम्भवे चर्व्याय चर्वणीयाय चर्वकाय चराय च रविन्दुसन्धिसंस्थाय महाचक्रेश ते नमः सर्वान्युस्यूतरूपाय सर्वाच्छादकशक्तये सर्वभक्षाय शर्वाय नमस्ते सर्वरूपिणे रम्याय वल्लभाक्रान्त देहार्धाय विनोदिने नमः प्रसन्न दुष्प्राप सौभाग्यफलदायिने तन्महेशाय तत्त्वाय वेदिने भवभेदिने महाभैरवनाथाय भक्तिगम्याय ते नमः शक्तिगर्भप्रबोधाय शरण्याय शरीरिणे शान्तिपुष्ट्यादिसाध्याय साधकाय नमो नमः रवत्कुण्डलनिगर्भ प्रबोध प्राप्तशक्तये तत्स्फोटनपटुप्राण परमाक्षररूपिणे समस्तव्यस्तसंग्रस्त रश्मिजालोदयात्मने नमस्तुभ्यं महासेन रूपिणे विश्वगर्भिणे रेवारवसमुद्भूता वह्निज्वालावभासिने घनीभूता विकल्पान्ध्या विश्वबन्धविलापिने भोगिनी स्पन्दनारूढ प्रौढमालब्धगर्भिणे नमस्ते सर्वभक्षाय परमामृतलोभिने नवकोटि समावेश भरिताखिलसृष्टये नमः शक्ते शरीराय कोटिद्वितय संगिने महामोह समाक्रांत जीववर्ग विबोधिने महेश्वराय जगतां नमः कारणबन्धवे स्तेनोन्मूलन दक्षैक त्रितये विश्वमूर्तये नमस्तेस्तु महादेव नाम्ने परसुधात्मने रुद्राविणे महावीर्य रुरुवंश विनाशिने रुद्राय द्राविताशेष बन्धनाय नमो नमः द्रवत्य रसास्वाद चर्वणोद्युक्तये नमः नमस्ते दश पूज्याय सर्वकारणहेतवे रूपातीत नमस्तुभ्यं नमस्ते बहुरूपिणे त्र्यम्बकाय त्रिधामातश्चारिणे च त्रिचक्षुषे पेशलोपाय लभ्याय भक्तिभाजां महात्मनां दुर्लभाय महाक्रान्ता चेतसां तु नमो नमः भयप्रदाय दुष्टानां भवाय भवभेदिने भव्याय त्वन्मयानां तु सर्वदाय नमो नमः अणूनां मुक्तये घोर घोर संसारदायिने घोरातिघोरमूढानां तिरस्कर्त्रे नमोऽस्तु ते इत्येवं स्तोत्रराजेन्द्रं महाभैरवभाषितं योगिनीनां परं सारं न दद्यद्यस्य कस्यचित् अदीक्षिते शठे क्रूरे निःसत्ये शुचिवर्जिते नास्तिके च खले मूर्खे प्रमत्ते विलुप्ते लसे गुरुशास्त्र सदाचार दूषके कलह प्रिये निर्दये चुंबके क्षुद्रे समयग्ने तदाम्बिके दाक्षिण्य रहिते पापे धर्महीने गर्विते पशूनां सन्निधौ देवे नोच्चार्यं सर्वथा क्वचित्। अस्य संस्मृतमात्रस्य विघ्ना नश्यन्ति सर्वश। गुह्यकायातुधानाश्च वेताला राक्षसादय दामराश्च पिशाचाश्च क्रूरसत्त्वाश्च पूतनः। व्याधे दुर्भिक्ष दौर्भाग्य मारिमोह विषादय गजव्याघ्रादयो दुष्टाः पलायन्ते च सर्वशः। सर्वे दुष्टाः प्रणश्यन्ति इत्याज्ञा परमेश्वरे। इति अघोरस्तोत्रं सम्पूर्णम्।